लालये प्रसेद प्रसेद श्रीं ह्रीं श्रीं श्रीमहालक्ष्म्यै नमः। ओं हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामस्मं पुरुषानहो अश्वपूर्वामृतमध्यां करो श्रीं देवीमुपक्वजे श्रीर्मा देवी जुषुदां कान्तोद्दां हिरण्यप्राकारामार्द्रां ज्वलन्तीं धुक्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वजे श्रियो चन्द्रां प्रभासां विदधाज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे तस्य तां वृणे आदित्यवर्णे तपसो जातो वनस्पतिस्तव वृक्षोदभिन्नः तस्य फलानि तपसानि आवृणि तस्य फलानि तपसानि दन्तु माजान्तराजास्तवाक्या अलक्ष्मीः उभयतु मां देव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां अलक्ष्मीर्न सजाम्यहो अभूतिमसमृद्धिं च सर्वान्निर्नद मे गृहात् गन्धद्वारां दुराधरुषां नित्यपुष्टाङ्करेषिणीम् ईश्वरीं सर्वभूतानां तामिहोपक्वजे श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनागोरूपमन्नस्य मजिश्री श्रियतां यशः कर्दमेन प्रजाभूता मयिदं भव कर्दमा श्रियं वासज मे कुले मातरं पद्ममालिनीम् स्निग्धानि दिक्लीतवस मे गृहे निजदेवीं मातरं श्रियं वासज मे कुले आर्द्रां पुष्करीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्मान् विन्देयं पुरुषानहो श्रियः पञ्चदशत्यञ्च श्रीकामस्तदञ्जपेद आनन्दः कर्दमश्चैव चिक्लीत इति विस्तृताः ऋषयस्ते त्रयः पुत्रा स्वयं श्रीदेवतां पद्मानने पद्मभूरो पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षीं हेरदौक्यो लभाम्यहो अस्वदायि च गोदायि धनदायि महाधने धनं मे दुर्दां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यौ अस्मस्मादाविगोरधौ प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभाक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निर्भाभां श्रीमहालक्ष्मीर्मुपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेय सोमं पिबत वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनीं नक्रोधोर्णमात्सर्यौ नलोभो न सुमावतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तौ जपेत् सदा।